राम राम राम. Suprabhatam Sarvesham. So first we'll start the prayer. Gurureva gatir gurumeva bhaje. Gurunaiva sahasmi namo gurave. Na guroh paramam shishurasmi guroh. Matirasti gurau mama pahi guro. ब्रवीमि संस्कृतं वाचा ध्यायामि संस्कृतं हृदा कुर्वे सेवाञ्च कायेन वन्दे संस्कृतमातरम् यो नरः संस्कृतव्योम्नि ह्यालयं रमते मुदा संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः. सर्वेषां हार्दं स्वागतम्. So today this is second class, and first we will do the Parayanam of Prarthana Stotrani. After that we will practice the Shabda Rupani and Dhatu Rupani. First we will learn Prathamaha Pataha Stotrani. All these has to be memorized. So those who want to recite, please raise your hand. Prema Bhagini. Vagishadhyas sumanasah. Vagishadhyas sumanasah. Vagishadhyas sumanasah. Sarvarthanam upakrame. Sarvarthanam upakrame. Sarvarthanam upakrame. Yannatva kritakrityasyuhu. Yannatva kritakrityasyuhu. Yannatva kritakrityasyuhu. Tannamami gajananam. Tannamami gajananam. Tannamami gajananam. Dhanyavadaha. Prakash Mahodaya. नमस्ते भगिनी. Namaste Bhagini. Dorbhiryukta chaturbihi. दोर्भिर्युक्ता चतुर्भिः दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालां स्फटिकमणिमयीमक्षमालां दधाना स्फटिकमणिमयीमक्षमालां दधाना हस्ते नैकेन पद्मम् हस्ते नैकेन पद्मम् हस्ते नैकेन पद्मम् सितमपि च शुकं पुस्तकं चापरेण सितमपि च शुकं पुस्तकं चापरेण सितमपि च शुकं पुस्तकं चापरेण. So there सितमपि ह्रस्व सितमपि yes. भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना भासमाना समाना भासमाना समाना सा मे वाग्देवतेयम् सा मे वाग्देवतेयन् सा मे वाग्देवतेयम् निवसतु वदने सर्वदा सुप्रसन्ना निवसतु वदने सर्वदा सुप्रसन्ना निवसतु वदने सर्वदा सुप्रसन्ना. धन्यवादः भगिनी. धन्यवाद. प्रिया शंकर भगिनी. सुप्रभातं महोदय. शान्ताकारं भुजगशयनं शान्ताकारं भुजगशयनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं पद्मनाभं सुरेशं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं विश्वाधारं गगनसदृशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं
मेघवर्णं शुभाङ्गं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं लक्ष्मीकान्तं कमलनयनं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं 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 वन्दे विष्णुं भवभयहरं वन्दे विष्णुं भवभयहरं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं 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 धन्यवादः धन्यवादः भगिनी। गोपाल कृष्णन महोदय। राम राम। राम राम राम। आद्यायामित तेजसे आद्यायामित तेजसे आद्यायामित तेजसे श्रुतिपदैः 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 वेद्याय साध्यायते वेद्याय साध्यायते वेद्याय साध्यायते विद्यानन्दमयात्मने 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 त्रिजगतः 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 संरक्षणोद्योगिने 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 ध्येयायाखिलयोगिभिः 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 सुरगणैः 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 ज्ञेयाय मायाविने गेयाय मायाविने गेयाय मायाविने सम्यक् ताण्डवसम्भ्रमाय सम्यक् ताण्डवसम्भ्रमाय सम्यक् ताण्डवसम्भ्रमाय जटिने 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 सेयन्नतिः शम्भवे सेयन्नतिः शम्भवे सेयन्नतिः शम्भवे। धन्यवादः महोदय। धन्यवादः। So now we will start Shabda Rupani. Maybe we have learnt so many Shabda Rupas in the first and second level and in from many other courses also. So let us revision all those Shabdas. Ujjwalah आरम्भं करोमि अनन्तरं वदतु। अकारान्तः पुल्लिङ्गः रामशब्दः अकारान्तः पुल्लिङ्गः रामशब्दः रामः रामौ रामाः रामः रामौ रामाः हे राम हे रामौ हे रामाः हे राम हे रामौ हे रामाः रामं रामौ रामान् रामं रामौ रामान् रामेण रामाभ्यां रामैः रामेण रामाभ्यां रामैः रामाय रामाभ्यां रामेभ्यः रामाय रामाभ्यां रामेभ्यः रामात् रामाभ्यां रामेभ्यः रामात् रामाभ्यां रामेभ्यः रामस्य रामयोः रामाणां रामस्य रामयोः रामाणां रामे रामयोः रामेषु रामे रामयोः रामेषु। धन्यवादः महोदय। In the same way we have to chant हर शब्द स्मर शब्द कृष्ण गोविन्द इत्यादयः शब्दाः अकारान्त पुल्लिङ्ग शब्दाः एवमेव भवन्ति। गीता भगिनी। अस्तु भगिनि, हरि ओम्। श्रूयते। आकारान्त स्त्रीलिङ्गः माला शब्दः आकारान्त स्त्रीलिङ्गः माला शब्दः माला माले मालाः
माला माले मालाः हे माले हे माले हे मालाः हे माले हे माले हे मालाः मालां माले मालाः मालां माले मालाः मालया मालाभ्यां मालाभिः मालया मालाभ्यां मालाभिः मालायै मालाभ्यां मालाभ्यः मालायै मालाभ्यां मालाभ्यः मालायाः मालाभ्यां मालाभ्यः मालायाः मालाभ्यां मालाभ्यः मालायाः मालयोः मालानां मालायाः मालयोः मालानां मालायां मालयोः मालासु मालायां मालयोः मालासु धन्यवादः भगिनी. धन्यवादः भगिनी. In the same way, Rama Shabda, Sita, Kshama, Geeta इत्यादयः शब्दाः भवन्ति. आदित्यन् महोदय. नमस्ते जी. नमस्ते. अकारान्तः नपुंसकलिङ्गः फलशब्दः. अकारान्तः नपुंसकलिङ्गः फलशब्दः. फलं फले फलानि. फलं फले फलानि. हे फल हे फले हे फलानि. हे फल हे फले हे फलानि. फलं फले फलानि. फलं फले फलानि. फलेन फलाभ्यां फलैः. फलेन फलाभ्यां फलैः. फलाय फलाभ्यां फलेभ्यः. फलाय फलाभ्यां फलेभ्यः. फलात् फलाभ्यां फलेभ्यः. फलात् फलाभ्यां फलेभ्यः. फलस्य फलयोः फलानां. फलस्य फलयोः फलानां. फले फलयोः फलेषु. फले फलयोः फलेषु. धन्यवादः. In the same way, Vana Shabda, Griha Shabda and Kula Shabda can be chanted. धन्यवादः महोदय. एवं भवन्ति. तत्र पुस्तकम् इत्यपि समानं भवति. यत्र रेफः भवति अथवा षकारः भवति. फॉर एग्जांपल इन पुष्प, पुष्प मीन्स अकारांत नपुंसकलिंग शब्द. दे पुष्पं पुष्पे पुष्पाणि. Instead of nakara, there pushpani natva will become. In the same way, in tritiya vibhakti ekavachana pushpena, pushpena pushpabhyam pushpaihi, and in shashti vibhakti pushpasya pushpayoho pushpanam. Like that, wherever repa and shakara comes, there in bahuvachana and tritiya eka vibhakti and shashti bahuvachana, there natva will happen. अग्रे धातुरूपाणि पश्यामः. आदौ अस्माभिः बहूनि धातुरूपाणि पठितानि. पठ धातुः वा गम धातुः वा इत्यादयः धातवः पठितानि. धातुरूपाणि पठितानि अस्माभिः. तत्र भूधातोः पुनरावर्तनं कुर्मः. अरुण महोदय. राम राम राम. राम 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 भगिनी. भूधातोः लट् लकार परस्मैपदरूपाणि. भूधातोः लट् लकार परस्मैपदरूपाणि. भवति भवतः भवन्ति. भवति भवतः भवन्ति. भवसि भवतः भवथा. भवसि भवतः भवथा. भवामि भवावः भवामः. भवामि भवावः भवामः. नेक्स्ट वन आल्सो महोदय. Oh. भूधातोः लृट् लकार परस्मैपदरूपाणि. भूधातोः लुट् लकार परस्मैपदरूपाणि. भविष्यति भविष्यथः
क्षम्यतां भविष्यति भविष्यतः भविष्यन्ति भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यतः भविष्यथा भविष्यसि भविष्यतः भविष्यथा भविष्यामि भविष्यावः भविष्यामः भविष्यामि भविष्यावः भविष्यामः। धन्यवादः। धन्यवादः। अर्चना भगिनी भूधातोः लोट्लकारपरस्मैपदरूपाणि भूधातोः लोट्लकारपरस्मैपदरूपाणि भवतु भवतात् भवतां भवन्तु भवतु भवतात् भवतां भवन्तु भव भवतात् भवतं भवत भव भवतात् भवतं भवत भवानि भवाव भवाम भवानि भवाव भवाम भूधातोः लङ्लकारपरस्मैपदरूपाणि भूधातोः लङ्लकारपरस्मैपदरूपाणि अभवत् अभवताम् अभवन् अभवत् अभवताम् अभवन् अभवः अभवतम् अभवत अभवः अभवतम् अभवत अभवम् अभवाव अभवाम अभवम् अभवाव अभवाम भवतः नाम महोदय अनीशा अनीश अस्तु धन्यवादाः याम् ईएस् महोदय राम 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 नमस्ते भगिनी नमस्ते भूधातोः विधिलिङ्लकारपरस्मैपदरूपाणि भूधातोः विधिलिङ्लकारपरस्मैपदरूपाणि भवेत् भवेतां भवेयुः भवेत् भवेतां भवेयुः भवेः भवेतं भवेत भवेः भवेतं भवेत भवेयं भवेव भवेम भवेयं भवेव भवेम नेक्स्ट वन आल्सो प्रायः इदं नूतनतया पठ्यमानमस्ति इति मन्ये अतः सो यू कैन चैंट ट्वाइस भगिनी भूधातोः लुङ्लकारपरस्मैपदरूपाणि भूधातोः लुङ्लकारपरस्मैपदरूपाणि भूधातोः लुङ्लकारपरस्मैपदरूपाणि अभूत् अभूताम् अभूवन् अभूत् अभूताम् अभूवन् अभूत् अभूताम् अभूवन् अभूः अभूतम् अभूत अभूः अभूतम् अभूत अभूः अभूतम् अभूत अभूवम् अभूव अभूम अभूवम् अभूव अभूम अभूवम् अभूव अभूम धन्यवादाः धन्यवादः भगिनी एवं अद्य किं पूर्वं पठितेषु भूधातोः अभ्यासः अस्माभिः कृतः अग्रे द्वितीयः पाठः सेकेंड लेसन so here related to Kalidasa we will going to learn Kalidasa is famous known as Kavikula Guruhu Kalidasah सः काव्यानि रचितवान् अस्ति तत्र तेन रचितेषु रघुवंशः कुमारसम्भवं किं पञ्चमहाकाव्येषु एकमस्ति other kavyas what he has written is Raghuvansha Kumarasambhava Meghadutam Rutusamharam and Malavikagnimitram Vikramorvashiyam Abhijnana Shakuntalam. So Malavikagnimitram Vikramorvashiyam and Abhijnana Shakuntalam are the Natakas. Anyani Kavyani Santi. So what we have in the syllabus, let us know. प्रायः संस्कृतेनैव विवरणं भवति यत्र क्वापि संशयः अस्ति चेत् आङ्ग्लभाषायामपि क्रियते
पुरा कालिदासः पुरा भोजभूपालस्य सभायाम् अनेके कवयः आसन् तेषामेकः कालिदासो नाम कालिदासः स्वप्रतिभया सर्वानन्यान् कवीन् अत्यशेत ततो भोजराजस्य तस्मिन् महान् आदरः तमेव सः कवीनां चक्रवर्तिनम् अमन्यत इतरे कवयः तदसहमानाः परोक्षे भूपतिम् अनिन्दन् अयं वृत्तान्तः कथञ्चित् भोजेन श्रुतः एकदा राजा सर्वान् कवीन् आहूय क ख ग घ इत्येतां समस्यां दत्त्वा तान् अब्रवीत् यः खल्विमां समस्यां पूरयति स एव कवीनां चक्रवर्ती इति परिगण्यते इति सो पूर्वं राज्ञामेव किं राज्यभारम् आसीत् तत्र किं भोजः इति कश्चन राजा तस्य सभायां in his court there are so many poets were there among those कालिदासः अपि एकः कविः आसीत् कालिदासः कीदृशः इति चेत् सः प्रतिभा with his talent सः स्वप्रतिभया सर्वान् अन्यान् कवीन् अत्यशेत कथमासीत् सः सर्वान् the poets were there no Kalidasa by his talent excelled all other poets तादृश प्रतिभा तस्य आसीत् ततो भोजराजस्य तस्मिन् महान् आदरः so for that reason the king Bhoja has great respect for Kalidasa तमेव सः कवीनां चक्रवर्तिनम् अमन्यत अतः किं भोजराजः किं कृतवान् सः एव कविषु चक्रवर्ती इति सः चिन्तितवान् he considered him Kalidasa as the emperor of the all poets परन्तु कथं सः वक्तुं शक्नोति अतः किं यदा एवं राजा मनसि चिन्तितवान् तदानीम् अन्ये कवयः the other poets were there no they असहमानाः आसन् तेषां राज्ञः एतादृशी भावना तेषां सोढुं न शक्तम् इच्छा सम्यक् इति न अभात् किं कृतवन्तः कवयः ते राजानं भोजभूपतिम् अनिन्दन् परोक्षे निन्दां कृतवन्तः एषः वृत्तान्तः ते scolded all the poets other poets were scolded behind the raja so that news was heard by the king Bhoja so what he did means kim kritavan sarvan kavin api ahutavan he called all the poets and gave some samasya what was the samasya ka kha ga gha इति समस्यां दत्तवान् and he told यः एतां समस्यां पूरयित्वा आगच्छति सः एव चक्रवर्ती इति परिगण्यते whoever complete this samasya he will be considered as emperor of the poets इति सः वदति अत्र समस्या नाम क ख ग घ इति अस्ति खलु तस्य कृते श्लोकरचना करणीया भवति तर्हि किं कृतवन्तः सर्वे अग्रे इति पश्यामः सर्वेपि कवयः गृहमेत्य परित्यज्य सर्वान् व्यवहारान् समस्यापूरणे निरता अभूवन् so all other poets went to their home गृहम् एत्य means आगत्य किं कृतवन्तः पुनः सर्वान् कार्याणि सर्वान् व्यवहारान् what are the other after coming to home the other duties of what they have to do in the home all those work they have left and samasya purane
nirata abhuvan. They are involved in completing the samasya. Param naikopi samasyam purayitum prabhavat. Parantu no one is able to complete the samasya given by the king. Paredyuhu te rajasabhamagatya mlanamukha atishtan. Kim samasyam purayitum na shaktavantah. Ataha paredyuhu, next day, paredyuhu te rajasabhamagatya. In the court, mlanamukhaha, with sad face, te kim kritavantah? Tatra tūshnim sthitavantah. Kalidasastu sabham prati agachan madhye margam तालीपत्रमयं पुस्तकमेकं हस्तेन गृहीत्वा पाठशालां गच्छन्तीं बालिकामेकाम् अपश्यत्. परन्तु इतोपि कालिदासः सभां न आगतः अस्ति. सः सभां प्रति, राजसभां प्रति गच्छन् आसीत्. तस्मिन् सन्दर्भे किं दृष्टवान् सः? मध्ये मार्गमध्ये गमनसमये तालीपत्रं पुस्तकं एकां बालिकां दृष्टवान्. सा किं गृहीतवती आसीत्. So that girl, he saw one small girl who was she was going to school. In her hand he saw tali patra, palm leaves, pustakam ekam hastena grihitva. She was holding a book of palm leaves and she was going to school. Sacha tam kavim drishtva pranamat. What did she do? She did namaskara to Kalidasa. Evam पुनः किं कृतवान्? प्राणमत्. तेन तस्यां प्रीतः सः कविः मुहूर्तं तया साकं सल्लपति स्म. So after seeing her, he started the conversation. What is this? What you are holding? Who are you? Who is your father? Like that. That conversation is like this. So Kalidasa asks the girl, Katvam Bale. O girl, who are you? Balika vadati. Kanchana Mala. My name is Kanchana Mala. Kalidasaha. Kasyaha putri. Whose daughter you are? Kanakalatayaha. After that he asks, Haste kimte. What is there in your hand? Tali patram. This is called tali patram. Palm leaves. Kava rekha. So kava rekha means what is written in that. So then the girl says ka kha ga gha. So now after this Kalidasah kim karoti? Sambhashanam jatam. Tatah kim karoti? Saha sabham agacchati. Idanim tat sambhashanam sarvam smarati. Tatosau Kalidasah sabham agachat. Saha sabham agacchati. Raja aprichat. Raja aprichat. Bho bhoho kavayaha. Yadi purita samasya pathyatam. Bhojarajaha kim pritchati? Samasya yadi bhavatbhihi purita asti. If you have completed the samasya, then please read. Sarve nirvachana adhomukhaha sthitaha. So the other poets are not completed. So all of them stood silent with their heads bent. Atha Kalidasah Peethaduttaya Vejidnyapat. Kalidasah kim kritavan? Peethad. He stood up and he said Vijnapitavan. Kimiti Rajan Purita Maya Samasya. I have completed the Samasya. Raja Praha Pathyatam. Raja kim vadati? Tarhi Pathatu. Samasya katham purita iti pathatu iti vadati. So then Kalidasah pathati.
कात्वं बाले काञ्चनमाला कस्याः पुत्री कनकलतायाः हस्ते किं ते तालीपत्रं का वा रेखा क ख ग घ। एवं कालिदासः समस्यां पठति। श्लोकमिमं श्रुत्वा सर्वेपि कवयः मात्सर्यं त्यक्त्वा कालिदासमेव कविचक्रवर्तिनम् अमन्यन्त। So after hearing this shloka or samasya, सर्वे कवयः किं कृतवन्तः? पूर्वं तेषां मात्सर्यम् आसीत्. They were jealous. किमर्थं राजा एतमेव कविचक्रवर्ती इति मन्यते इति मात्सर्यम् आसीत्. परन्तु एतं श्लोकम् एतां समस्यां श्रुत्वा सर्वेपि मात्सर्यं त्यक्त्वा कालिदासः एव कविचक्रवर्ती इति ते सर्वे किं स्व अभिप्रायं प्रकटीकृतवन्तः. सो हियर अमन्यन्त मन धातुः मन्यते मन्येते मन्यन्ते इट इज लट्लकार फॉर्म. अमन्यन्त लङ्लकार बहुवचन फॉर्म अबुध्यन्त ज्ञातवन्तः इत्यादि अर्थः भवति. So in this lesson, if you have any doubts, let me know. Please raise your hand. And if you observe here, so atra vayam swarasandhim pathitavantah. In the second level, we have learnt swarasandhi. Tadrishan sandhi yatra asti. Tadrishanam sankalanam kuruntu. You can make a list. And somewhere, if you observe here, sarvan anyan, kaveen atyasheta, kaveen ahuya. Atra sarvatra योजनं कृतमस्ति. वर्णयोः योजनं कृतमस्ति. सर्वान् अन्यान् कवीन् अत्यशेत अति अशेत. अशेत इति शीङ् धातुः. शीङ् स्वप्ने इति धातुः. तत्र लङ्लकारे प्रथमपुरुष एकवचनरूपं. महान् आदरः. अत्रापि महान् आदरः. किं Varnas are joined here. Chakravartinam amanyata. Chakravartinam. Makaraha akaraha. Makara akarayoho melanam kritamasti. Kavayas tad asahamanaha. Kavayaha tad asahamanaha. Visarga sandhi is there. Visarga sandhim we will learn. Visarga sandhi and Vyanjana sandhi we will learn later. But for now, let us know what is sandhi here. So kavayaha tad kavayas tad ityatra visarga sandhihi. Tad asahamanaha atra vyanjana sandhihi asti. Khalu imam khalvimam atra khalu madhu arihi इति पूर्वम् अस्माभिः दृष्टम् उदाहरणं. तद्वत् अत्रापि खल्विमां यण् सन्धिः भवति. एतादृशं भवन्तः एव एकं लिस्ट् कुर्वन्तु. तदानीं ज्ञातुं शक्यते यत् पुनरावर्तनमपि भवति. So along that there are so many avyayas also there and twa tumun lep pratyayah api santi. So graham etya is not there. Parityajya is lebanta. And naikopi is sarvepi naikopi purva rupa sandhi. Kalidasaha tu kalidasastu visarga sandhi. Grihitva tva pratyayah. Drishtva tva pratyayah. Tatosau is also purva rupa sandhi. Sabham agachat atra varnayoho melanam kritamasti. And raja aprichat savarna dirgha sandhihi. Vyajidnyapat. So here V is upasarga
अजिज्ञपत् इति रूपं भवति तत्र ज्ञाधातुः लुङ्लकाररूपं व्यजिज्ञपत् इति भवति पीठादुत्थाय here also व्यञ्जन सन्धि is there we'll learn that later श्रुत्वा श्रुत्वा is त्वा प्रत्यय सर्वेपि श्रुत्वा त्यक्त्वा both are त्वा प्रत्यय and सर्वेपि पूर्वरूप सन्धिः इदानीम् अत्र ज्योत्स्ना भगिनी एनी क्वेश्चन्स आं महोदय नमस्ते नमस्ते। पूर्वतनपुटे किमपि एकः पदमस्ति प्रायः द्वितीयपुटे इदमेव आम् अत्र परेद्युः नेक्स्ट डे इति अर्थः ओ अस्तु कीदृशं अद्युः परे न परेद्युः इत्येव समस्तपदमेव? आम् समस्तपदमेव अस्तु धन्यवादः धन्यवादः तर्हि अनेन सह एकवारं पठनाभ्यासमपि कुर्मः वयं सो यः कोऽपि पठितुम् इच्छति चेत् प्लीज रेज योर हैंड दोस् हू डिड नॉट गेट द चांस दे कैन रेज किशोर महोदय महोदय एकः प्रश्नम् अपि अस्ति पठ्यतां कर्मणि प्रयोगे अस्ति किं लोट्लकारे किम् अस्ति आम् भावकर्मणोः भवति अस्तु कालिदास पूरा भोजभूपालस्य सभायाम् अनेके कवयः आसन् तेषाम् एकः कालिदासो नाम कालिदासः स्वप्रतिभया सर्वानन्यान् कवीन् नत्यसेत सर्वान् when you split सर्वान् अन्यान् कवीन् अत्यशेत like that सर्वानन्यान् कवी नत्यसेत ततो भोजराजस्य तस्मिन् महानादरः तमेव सः कवीनां चक्रवर्ती नम मन्यत चक्रवर्तिनम् अमन्यत चक्रवर्ती नमन्यत नम मन्यत you can split महोदय चक्रवर्तिनम् अमन्यत अस्तु हम चक्रवर्तिनम् अमन्यत इतरे कवयस्य कवयः तदसहमानाः तदसहमानाः वृक्षे भोजभूपति मनिन्दन् अयं वृत्तान्तः कथञ्चित् भोजेन च्युतः एकदा राजा सर्वान् कविनाहूय घ इत्येतां समस्यां दत्त्वा तान् ब्रवीत् यः खल्विमां समस्यां पूरयति स एव कवीनां चक्रवर्ती परिगण्यते इति धन्यवादः यदा क्लिष्टपदानि इति भासन्ते तदानीं we can split that सर्वान् अन्यान् कवीन् अत्यशेत if we want to read together सर्वान् अन्यान् स्वप्रतिभया सर्वान् अन्यान् कवीन् अत्यशेत in the same way चक्रवर्तिनम् अमन्यत कवयस्तदसहमानाः परोक्षे भोजभूपतिमनिन्दन् इति एवं क्रमेण पठनाभ्यासः भवति चेत् एकवारं मिलित्वा पठितुं शक्नुमः सो नेक्स्ट जयराम महोदय राम राम मैम राम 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 सर्वेपि कवयः गृहमेत्य परित्यज्य
सर्वान् व्यवहारान् समस्यापूरणे निरता अभूवन् परं नैको अपि समस्यां पूरयितुं प्राभवत् परेद्युः ते राजसभाम् आगत्य म्लानमुखा अतिष्ठन् कालिदासस्तु सभां प्रति आगच्छन् मध्ये मार्गं तालिपत्रमयं पुस्तकमेकं हस्तेन गृहीत्वा पाठशालां गच्छन्तीं बालिकामेकाम् अपश्यत् सा च तं कविं दृष्ट्वा प्राणमत् उत्तमम् धन्यवादः धन्यवादः मैम कुमार महोदय नमस्ते भगिनी नमस्ते तेन तस्यां प्रीतः स कविः मुहूर्तं तया साकं संलपित स्म कालिदासः कान्त्वं बालिका काञ्चनमाला कालिदासः कस्याः पुत्री बालिका कनकलताय कालिदासः हस्ते किं ते बालिका तालीपत्रं कालिदासः का वा रेखा बालिका का ख गा घ धन्यवादः पार्वती भगिनी नमस्ते भगिनी नमस्ते ततोऽसौ कालिदासः सभाम् आगच्छत् राजा अपृच्छत् भोः कवयः यदि पूरिता समस्या पठ्यताम् सर्वे निर्वचना अधोमुखाः स्थिताः अथ कालिदासः पीठात् उत्थाय व्यजिज्ञपत् राजन् पूरिता मया समस्या राजा प्राह पठ्यताम् सम्यक् धन्यवादः भगिनी धन्यवादः भगिनी शंकर महोदय हरिः ओम् आर्ये कालिदासः पठति का त्वं बाले काञ्चनमाला कस्याः पुत्री कनकलतयाः हस्ते किं ते तालीपत्रं का वा रेखा कख गघ श्लोकमिमं श्रुत्वा सर्वे अपि कवयः मात्सर्यं त्यक्त्वा कालिदासमेव कविचक्रवर्ती नममन्यत कविचक्रवर्तिनम् अमन्यन्त कविचक्रवर्तिनम् अमन्यत धन्यवादः धन्यवादः So Kalidasa has written Kalidasa has completed the samasya of ka kha ga gha. Tarhi asmabhi kim karaniyam cha cha ja ja ityasya prayatnam kurmah. Agrima saptahe sarvepi kritva agachanti iti manye. Cha cha ja ja iti samasya. Prayatnam kurmah. Vayam Kalidasah tu na parantu लघु प्रयत्नं कुर्मः अस्तु तर्हि अस्य एव पाठस्य अभ्यासान् पश्यामः अधुना तत्र किं पर्यायपदानि भवन्ति पर्यायपदानि तत्र वृत्तान्तः इति अस्ति तस्य सिनोनिम्स् किं किम् इति पश्यामः वार्ता प्रवृत्तिः उदन्तः इति पर्यायपदानि तस्य एव अमरपङ्क्तिः कथमस्ति वार्ता प्रवृत्तिर्वृत्तान्तः उदन्तः स्यात् इति अमरपङ्क्तिः अस्ति एवमेव साकम् अथवा सह इति वयं यत् उपयोगं कुर्मः तत्र सार्धं सत्रा समं सह इत्येतानि पर्यायपदानि पङ्क्तिः कथमस्ति सार्धं तु साकं सत्रा समं सह इति अमरपङ्क्तिः अस्ति अत्र सर्वत्र if you observe here the linga of that word is given in brackets varta and pravritti strilinga udantaha pullinga vrittantaha is also pullinga and all these are the
synonyms of sakam, all are avyayas. So what is the rule of avyaya? Sadrisham trishu lingeshu sarvasu cha vibhaktishu vachaneshu cha sarveshu yannavyeti tadavyayam. So in all linga and vachana vibhakti, avyaya doesn't change the form. It is same as in all vachana vibhakti and linga. So sardham, satra, samam, saha and sakam all are avyayas. So these are the given lines are the Amara Pankti lines. So in the last Dvitiya also, from Prathama also we are learning the Amara Panktis. Here also we will be learning the Amara Panktis. So Abhyasam Pashyamaha. Sudha Bhagini. संस्कृते उत्तरं लिखत कालिदासः कस्य सभायामासीत्? कालिदासः भोजभूपालस्य सभायामासीत्. सम्यक्. भोजस्य कस्मिन् महानादर आसीत्? भोजस्य कालिदासे महानादर आसीत्. भोजेन किं कृतं? भोजेन क ख ग घ इत्येषा समस्या दत्ता. सम्यक्. धन्यवादः भगिनी. श्रीनिवासन महोदय. भगिनी. संस्कृतम् उत्तरं लिखत. संस्कृते उत्तरं लिखत. ते उत्तरं लिखत. बालिकायाः हस्ते किम् आसीत्? किम् आसीत्? बालिकायाः तालिपत्रम् आसीत्. सम्यक्. बालिकायाः हस्ते तालिपत्रम् आसीत्. तालिपत्रमयं पुस्तकम् आसीत्. केन समस्या पूरिताः? पूरिताः इति अस्ति वा? पूरिता. केन समस्या? उत्तरं. Who has completed the samasya? कालिदासः समस्या पूरिता. So kena is there. The question is kena in tritiya. Answer should be Kalidasena samasya. कालिदासेन समस्या पूरिता. सम्यक्. धन्यवादः महोदय. नेक्स्ट लता भगिनी. नमस्ते. विभज्य संधिनाम लिखत. खल्विमां खलु प्लस इमां यण् संधिः. सम्यक्. सर्वेपि सर्वे प्लस अपि पूर्वरूप संधिः. सम्यक्. न एकः प्लस न प्लस एकः प्लस अपि न प्लस एकः वृद्धि संधिः. एकः प्लस अपि पूर्वरूप संधिः. सम्यक्. प्राह प्र प्लस आह सवर्ण दीर्घ संधि. चक्रवर्ती चक्रवर्ती प्लस इति सवर्ण दीर्घ संधि. उत्तमं भगिनी. So धन्यवादः. So we have to remember the sandhis, whatever we have learned in the previous level. We have to learn them. We have to remember basically. So third main sarva purusha vachaneshu likhata. So there are 4 or 5 dhatu rupas are given. Single. So here amanyanta was the question. Amanyanta ityasya iti padasya sarva purusha vachaneshu likhata rupani likhata iti asti. Atra मया साक्षात् रूपाणि एव दत्तानि सन्ति. अन्नपूर्णा भगिनी. राम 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 भगिनी. राम राम राम.
पाठयामि, अनुवदतु। ओके। मन धातोः लङ्लकारपरस्मैपदरूपाणि मन् धातोः लङ्लकारपरस्मैपदरूपाणि द्विवारं मन् धातोः लङ्लकारपरस्मैपदरूपाणि अमन्यत अमन्येताम् अमन्यन्त अमन्यत अमन्येताम् अमन्यन्त अमन्यत अमन्येताम् अमन्यन्त अमन्यथाः अमन्येथाम् अमन्यध्वम् अमन्यथाः अमन्येथाम् अमन्यध्वम् अमन्यथाः अमन्येथाम् अमन्यध्वम् अमन्ये अमन्यावहि अमन्यामहि अमन्ये अमन्यावहि अमन्यामहि अमन्ये अमन्यावहि अमन्यामहि. I am धन्यवादाः very happy to see you again, Bhagini. धन्यवादाः भगिनी धन्यवादः भगिनी. I am very happy. धन्यवादाः. एवम् अन्ये गृहकार्यं किम् इति चेत्, so there are other questions are there. पठ्यताम्, अपृच्छत्, अभूत् इति एतेषां धातुरूपाणां सर्वाणि रूपाणि, प्रथमपुरुष, मध्यमपुरुष, उत्तमपुरुष, सर्वपुरुषवचनानि अपि लेखनीयानि. And other main is एभिः पदैः वाक्यानि रचयत. एत्य, श्रुतः, एव, अमन्यत, समस्या इति 5 पदानि सन्ति. एतेषां किं करणीयम्? एतानि पदानि उपयुज्य वाक्यानि रचयितव्यानि. सो एत्य इत्यस्य आगत्य इति अर्थः. श्रुतः, ऐ हर्ड इति अर्थः. एव इति अव्ययम्. तत्र you can use you have used you are familiar with this word. Amanyata, this is एकवचने अस्ति. अमन्यत लुङ्लकारस्य एकवचनरूपम्. समस्या is also, now based on the lesson also you can make sentence, you can make your own sentence, or you can do some other. बालकः गृहमेत्य गृहकार्यं करोति, like that you can make. So you can practice that. Along with this, I will give some more, I will upload the Word document form of some other questions. So you can solve that also. Maybe by Friday, I will be uploading the questions. It will be in the Word document PDF. It will be in that format. And once maybe after Wednesday, before Wednesday, the key answer of the same questions will be uploaded in the curriculum section. Hope it is clear. प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति. So those who have raised hand, if you have any doubts, you can ask. P.S. Krishnan Mahodaya. One more thing. What is the meaning of Vyajijnapat? Vijñapitavan. He himself, yes. धन्यवादः महोदय. Thank you. किशोर महोदय. महोदय एतय किम् अस्ति? क्रियापदम् अस्ति या किम् अस्ति एतय? एतया किमस्ति? एतत् शब्दस्य स्त्रीलिङ्गरूपम्. एतत् शब्दः स्त्रीलिङ्गे तृतीया विभक्ति एकवचनम्. एतया. धन्यवादः महोदय. आदित्यन् महोदय. Bhagini,
slides are they available on the website to be seen now? Yes, Mahoday, it's uploaded Wednesday only. Okay. You can check that. Okay. On the website we can access it, is it? Yes, yes. Sure, I will try. Thank you. Ujjwal Mahodaya. अव्ययानां कृते साकं सार्धं सत्रा समं सह. Which vibhakti do we use? Tritiya vibhakti. Tritiya vibhakti. Yes. Ramena saha. So same for all, like Ramena Sardham, Ramena Yes. Satra, Yes, Ramena Samam. Okay. Thank you. धन्यवादः. प्रकाश मोहिनी भगिनी. Can you explain Kavin Natya Shete? Split भगिनी. Yes, split. And Okay. also Kavi. the Wednesday audio is not uploaded. Video or audio. Okay, I will check भगिनी that. Only PDF is there. Okay, I will check that. So Kavin Ati Asheta. Kavin Atyasheta. Kavin Ati Asheta. Yes. Oh, धन्यवाद. Amita Bhargav Bhagini. Will you be giving the sandhis of the words in the chapter? So the whatever the exercises in the lesson that I will be giving Bhagini. Along with that, some more exercise like Viruddharthaka Padani Likhata or any synonyms that can be given. Not everywhere I may give the sandhi, but you need to observe those things because now we are in the third level. So and in the syllabus we have Visarga Sandhi and Vyanjana Sandhi is also there. That's why we have to remember the previous sandhis which we have learned in Swara Sandhi. All those we need to remember. No, we remember some of them, but just to check whether you're doing it correctly. My suggestion was. Yes, I will give that again. No problem. धन्यवादः. Gopal Mahodaya, Gopal Krishnan Mahodaya. Ram Mahodaya. Ram. The last lesson which was done, the Prarthana, I am not able to download it. Where is the option for downloading that video and PDF? It's not available on video. 1 minute, Mahodaya. I'll check. Just check. Video, I think it is not uploaded yet. Even the PDF, I am unable to download. PDF you can download, Mahodaya. No, there is no option available. Okay, 1 minute. Let me check. Okay, any other questions, Mahodaya? No other question. I will go through the lesson and then come back with doubts. Okay. The samasya word is doubt, isn't it? Samasya, how do you define in English? So problem also we can say that. Not particularly. So some of the words are non-translatable. So here we can take as a problem. Sandeha. Sandeha, yeah, synonym can be. So sandeha, samshayaha, it may be the samasya is like. So basically, here in this lesson, samasya means the one pada or something is given. Based on that, the poet has to create a shloka based on that one line or some word. So if you observe some of the Ashtavadhana like that, there you can, so there are the samasya are creating the shloka. There are multiple ways are there. So here it is a small sample, we can say it like that. I see. Okay, thank you. Dhanyavada.
Okay, धन्यवादः महोदय. Just I am checking that. Let you know, महोदय. So any other questions? Nalini Bhagini. Namaste, Ragni. Namaste. That praha word is avyayam padam, isn't it? Praha. No. Aha. Aha, ahatuhu, ahuhu. So aha is what? Dhatu Rupa. Dhatu Rupa. Yes. Astu. Pra is upasarga. Astu. Dhanyavad. Rajaraman Mahodaya. Namaste. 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 The first paragraph, can you show in the this one Kalidasa part? Oh, 1 minute. Yes. Yes. Khal Viman. What is Vam? Khal Viman. What is the meaning? Khalu. Yes. Khal. What is the Sandhi Vichhed or Sandhi Vichhed? Khalu imam is Sandhi Vicheda. Okay, come. What is the meaning? Artha? Arthaha. So khalu, somewhere we are arogyam samyak asti khalu. We will use like that. Okay. Khal vimam. Yeah, khalu. Is it not? Is it not like that? Like that. Khalu. So khal vimam. Mam matlab? Imam samasyam. Imam samasyam. यह खलु विमाम समस्याम पूरयति स ये कविनाम. Okay. This book, another thing is, this is a new syllabus book or old one? Old one only, Mahodaya. अच्छा, old one. Okay. धन्यवाद. Okay. धन्यवाद. Ramachandram Mahodaya. Namaskar, Bhakta. Namaste. Man dhatoho dhatu rupani, what was shown, I think it was mentioned as Parasmay Padam instead of Atmane Padam. Did I see Yes. it? Yes, Atmane Padam. I will correct that. Oh, thank you. That's all. Okay. Dhanyavadah Mahodaya. Srini Mahodaya. Namaste Bhagini. Namaste. अस्मिन् कथायाम् एकः शब्दः अस्ति गच्छन्तीम्. अत्र गच्छन्तीम् अर्थः किम्? So गच्छन्तीं बालिकाम् इत्यत्र अन्वयः. बालिका गच्छन्ती बालिका गच्छन्तीं बालिकाम्. So one who is going, present continuous. गच्छन्तीं बालिकाम्. लट्लकारे गच्छन्ती अस्ति. गच्छन्तीम् इत्युक्ते कः लकारः? लकारः नास्ति अत्र. किं शब्दं गच्छन्ती इति शब्दः. गच्छन् इति पुल्लिङ्गे भवति. गच्छन्ती इति स्त्रीलिङ्गे भवति. धन्यवादः. रश्मि भगिनी, अन्तिम अवकाशः. Namaste Bhagini. Namaste. The rules like Sahasartham Samam, which comes in Tritiya Vibhakti, those kind of rules which we learnt in Dvitiya, is it possible to put all the summary of those as a document in the curriculum? Okay. Maybe you can refer to the Dvitiya once, Bhagini. Later will be, if you have any doubts, you can ask. Okay. Thank you. Dhanyavadah. So, can you see my screen? So here the video is also available. So if you click on video, it is available here. And the PDF. So you are not able to download this, Mahodaya, isn't it? Okay, we will check and let you know the download option. Because little changes are being done in the backend. So we'll let you know that. Dhanyavadah. Anye kepi prashnaः सन्ति वा? यदि न सन्ति तर्हि सीतारामन् महोदय. नमस्ते महोदय. नमस्ते. भोः द्विवारं यूस् कृतवन्तः. तथा नियमः नास्ति, एकवारमेव उपयोक्तव्यम् इति.
कर्तुं शक्यते। धन्यवादः। तर्हि अद्य समापयामः। पुनः अग्रिम सोमवासरे मेलिष्यामः। धन्यवादाः। राम राम राम. Word document PDF will be, the questions PDF will be uploaded by Saturday, and the answer key may be by Wednesday, I think. So please practice the previous shabdas you have, Shabdarupas and Dhaturupas and Swarasandhi. We have learnt in the last 2 levels. Please practice them, and those will be very helpful. Once you start practicing or do revision from now itself, it will be very helpful when you are going to write the exam. So in the last minute, please don't keep start from today itself. Dhanyavadaha. Ram Ram.